सर्वेभ्यो नमस्काराः। ध्वनिः आयाति? आम् आयाति। महतः हरि ओम। ओम अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। महतो हर्षस्य विषयोऽयं यत् छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन अत्र 15 दिवसात्मक संस्कृत महोत्सवस्य उद्घाटन समारोहः इदानीम् आरभ्यते। अस्मिन् समारोहे अत्र मुख्यातिथिरूपेण अस्माकं गुरु घासीदास केंद्रीय विश्वविद्यालयस्य यशस्वी कुलपति महाभागाः प्रोफेसर आलोक चक्रवाल महाभागाः सन्ति। एतेषां स्वागतम्। अस्य महोत्सवस्य उद्घाटन समारोहस्य च विशिष्टातिथयः सन्ति अस्माकं मातृकल्पाः, व्याकरणशास्त्रे कृत भूरि परिश्रमाः आचार्याः मातृकल्पाः प्रोफेसर दीक्षित पुष्पा महाभागाः। एतासां चरणकमलेषु वंदनं करोमि। अथ च अस्य कार्यक्रमस्य अध्यक्षाः सन्ति राज्य गोसेवा आयोगस्य अध्यक्षाः राजेश्री डॉक्टर रामसुंदर दास महाभागाः। इदानीं ते मन्ये नागताः, तेषामत्रापि स्वागतं व्याहरामि। इदानीं सर्वप्रथमं तु वस्तुतः विघ्नविघाताय मंगलाचरणम् आचरणीयमिति कृत्वा मंगलाचरणाय संस्थानस्य सदस्याः मोहन पाठक महाभागाः आगत्य आचरणं विधास्यन्ति। आचार्याः हरि ओम। चंद्रमा मनसो जातको गुर्यो जायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत। प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं स्वस्ताये आत्मसनि प्रजासनि पशुसनि लोकसन्नभयसन् अग्निः प्रजां बहुलं मे करोत्वन्नं पयोरेतु अस्मात्तु धत्तः। हरिः ओम। ओम नमो गणेभ्यो गणपतिभ्यो नमो नमो प्रातेभ्यो प्रातपतिभ्यो नमो नमो घृतेभ्यो घृतपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। ओम जाग्रतो दूरमुदैति दैवन्तादु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिघां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। चमयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम मंगलम भगवान शंभो मंगलम वृषभध्वज मंगलम पार्वतीनाथ मंगलाय तनो शिवः।
नवमिड्यते भवकुशे तडिदम्बराय कुञ्जावतंसन्मुखाय वन्यस्रजे कवलवेत्र विषाणवेणो लक्ष्मस्त्रिये पांगजाय। बोले लक्ष्मी नारायण भगवान की जय। भगवान की जय। की जय। सर्वेभ्यो नमो नमः। धन्यवादाः आचार्याः। एतदनन्तरं सर्वेषां विदुषां विदुषीणां च स्वागत महोदयाः सन्ति। एताः सन्ति। एताः प्रार्थे यत् आगत्यत्र स्वागतगीतेन गायन्तु इति। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरुगीर्वाण भाषायाः त्वदीयं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मे तत् इयं मङ्गलमयी वेला। वयं यत् बालकायेते त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्तिः न काचित् साधना शक्तिः। न काचिद् भावना भक्तिः न काचित् साधना शक्तिः। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहि श्रीमन् निवेदन्मेतदेवैकं। न बाला विस्मृतिं नेयः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। धन्यवादाः। भवत्याः अपि स्वागतम् अत्र। अधुना संस्थानस्य छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य सदस्याः आचार्य रूपेन्द्र कुमार तिवारी महाभागाः प्रार्थ्यन्ते ते अत्र आमुखपटले अस्मिन् आगत्य 15 दिवसात्मक संस्कृत महोत्सवस्य यत् प्रास्ताविकं वर्तते तत् समुपस्थापयन्तु आचार्याः तिवारी महाभागाः। कदा चित्कालिंदी
तट विपिन संगीत करो मुदा धीरी नारी वदन कमला स्वाद मधुपः रमा शंभु ब्रह्मा सुरपति गणेशार्चित पदो जगन्नाथ स्वामी नयन पथगामी भवतु मे जगन्नाथ स्वामी नयन पथगामी भवतु मे। नमः सभाभ्यः। अत्यंत हर्षोऽयं विषयः। इदानीम् अहमस्मि रूपेन्द्र कुमार तिवारी। हर्षस्य अयं विषयः यद् प्रत्येक वर्षस्य इव अस्मिन् वर्षेपि यद् 5-10 दिवसात्मक संस्कृत महोत्सवस्य समारोहः भवति अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थाने। भवन्तः सर्वे जानन्ति अद्य 8सप्ततितमोत्तर-द्विसहस्रवैक्रमाब्दे श्रावणमासे शुक्लपक्षे प्रतिपदायां तिथौ अयम् उत्सवः भवति। अद्य उद्घाटन सत्रः वर्तते। अस्यां सभायां राजन्ते ते सन्ति। अहं वच्मि इदानीम् अस्माकं मुख्य अतिथयः सन्ति कुलपति महाभागाः गुरु घासीदास केंद्रीय विश्वविद्यालय बिलासपुरतः प्रोफेसर आलोक कुमार चक्रवालाः महोदयाः। तेषाम् अस्यां सभायां हार्दं स्वागतं व्याहरामि। तदनन्तरं राजन्ते अस्माकं मातरः सर्वे जानन्ति बिलासपुरस्य गौरवाः। इदानीं विशिष्टातिथि पदम् अलङ्कुर्वाणाः सन्ति। तथा च पाणिनी शोध संस्थानस्य निर्देशिका अपि सन्ति। तेषामपि चरणकमलेभ्यो नमः। तत्पश्चात् अध्यक्षाः सन्ति राज्य गोसेवा आयोगस्य महामण्डलेश्वराः राजश्री विद्यावारिधयः श्रीमन्तः रामसुन्दर दास महाभागाः। तेषामपि चरणकमलेषु प्रणमामि। इतोपि सम्माननीय विद्वांसः सन्ति। तथा च अस्माकं धर्म संस्कृति प्रचारकाः सन्ति। ते पंडित द्वारिकानाथ झा महाभागाः, पंडित धर्मेंद्र कुमार पाठक महाभागाः सन्ति। तेषामपि चरणकमलेषु प्रणमामि। इदानीं भवन्तः सर्वे जानन्ति अद्यतन संचालकाः अस्माकं मित्रमणयः तथा च अस्य संस्थानस्य सचिव पदम् अलङ्कुर्वाणः अस्माकं मनीष शर्म महाभागाः। तेषामपि चरणकमलेषु प्रणमामि। भवन्तः इदानीम् अहं प्रस्ताविका प्रस्तौमि। अत्र किं कार्यक्रमं वा कानि कार्यक्रमाणि भविष्यन्ति तेषां विषये वच्मि। संपूर्ण अगस्त मासस्य एव कार्यक्रमः वर्तते। अतः वच्मि सर्वप्रथमम् अन्ताराष्ट्रीय संगोष्ठी विदुषां व्याख्यानं भविष्यन्ति।
तद सर्वप्रथमम् 11 दिनांके अगस्त मासे वाक्यपदीयानुसारं शब्द स्वरूपाधिगम विवेचनम्। अस्य व्याख्यानस्य वक्तारः सन्ति प्रोफेसर प्रमोद शर्मणः, प्राध्यापकः संस्कृत विभाग JNU तः। तत्पश्चात् 13तमे दिनांके भविष्यति वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता। अस्य वक्तारः विद्यावारिधयः मधुसूदन शर्मणः, प्राध्यापकः ज्योतिष विभागः संपूर्णानंद संस्कृत विश्वविद्यालय वाराणसीतः। तत्पश्चात् 15तमे दिनांके अगस्त मासे भविष्यति आयुर्वेदस्य वर्तमान प्रासंगिकता। अस्य वक्तारः वर्तते विद्यावारिधि नवनिहाल गौतम महाभागाः, प्राध्यापकः संस्कृत विभाग केंद्रीय सागर विश्वविद्यालयतः। तत्पश्चात् 17तमे दिनांके अगस्त मासे भविष्यति अथर्ववेदे शोध संभावना। आम अथर्ववेदे शोध संभावना। अस्य वक्तारः प्रोफेसर भाव प्रकाश गांधी महाभागाः, संस्कृत विभाग किम संस्कृत महाविद्यालय गांधी नगर तः। तदा तत्पश्चात् भविष्यति 19तमे दिनांके अगस्त मासे अव्ययानां संख्यावाचित्व विचारः। पुनर्वच्मि, अव्ययानां संख्यावाचित्व विचारः। अमेरिकातः सन्ति सुश्री राधा बिलेंडर, शोधच्छात्रा संस्कृत विभाग हार्वर्ड यूनिवर्सिटी अमेरिकातः। तत्पश्चात् 20तमे दिनांके अगस्त मासे भविष्यति रघुवंश महाकाव्ये आनारथ वर्तमनाम विचारः। पुनर्वच्मि, रघुवंश महाकाव्ये आनारथ वर्तमनाम विचारः। अस्य वक्तारः सन्ति मनसुख मोलिया, प्रोफेसर मनसुख मोलिया महाभागाः, संस्कृत विभागाध्यक्षाः सौराष्ट्र विश्वविद्यालयतः। पश्चात् 21तमे दिनांके अगस्त मासे भविष्यति व्याख्यानं न्याय दर्शनानुसारं लक्षण लक्षण विमर्शः। पुनर्वच्मि, न्याय दर्शनानुसारं लक्षण लक्षण विमर्शः। अस्य वक्तारः प्रोफेसर विश्वनाथ धीतालः, प्राध्यापकः वाराणसी हिंदू विश्वविद्यालय वाराणसीतः। एतत् तु अभवत् विदुषां व्याख्यानं। तदनन्तरं प्रतियोगितायाः अपि आयोजनं भविष्यति। तस्य स्वरूपम् इत्थं वर्तते। 10तमे दिनांके अगस्त मासे प्रतियोगिता नाम प्रथमं समाचार वाचनम्। तत्र तात्कालिक घटनाधारितं मौलिक कथा वाचनं भविष्यति। तदनन्तरम् अत्र 3 निमेषाः समयः दातव्यं भविष्यति। अत्र अस्मिन् अष्टमी कक्षातः स्नातकोत्तर यावत् छात्राः भागं ग्रहीष्यन्ति। तदनन्तरं 12तमे दिनांके अगस्त मासे सस्वर श्लोक वाचनं तथा च लघु कथा वाचनम्। अस्मिन् पंचतंत्राधारितं भविष्यति। वक्तुं शक्यते पंचतंत्रात् लघुकथा। अस्यामपि प्रतियोगितायाम् अष्टमी कक्षातः यावत् छात्राः अत्र भागं नेष्यन्ति। तदनन्तरं 14तमे दिनांके
अगस्त मासे संस्कृत गीत प्रतियोगिता, पुनर्वच्मि संस्कृत गीत प्रतियोगिता प्रौढछात्राः प्रौढछात्राणां कृते अस्ति। तथातः अष्टमी कक्षातः स्नातकोत्तरं यावत् ये छात्राः सन्ति ते भागं ग्रहीष्यन्ति। तदनन्तरं 16तमे दिनाङ्के अगस्त मासे पाणिनी सूत्रान्त्याक्षरी प्रतियोगिता, पुनर्वच्मि पाणिनी सूत्रान्त्याक्षरी सर्वेषां छात्राणां कृते अस्ति। तदनन्तरं 18तमे दिनाङ्के श्लोकान्त्याक्षरी भविष्यति प्रतियोगिता। प्रौढछात्राः अपि अस्यां प्रतियोगितायां भागं नेष्यन्ति। तथा च अष्टमी यावदपि एतादृशं प्रतियोगितायाः स्वरूपं वर्तते। अतः भवन्तः ये श्रोतारः सन्ति, ये प्रतियोगितायां भागं ग्रहीतुम् इच्छन्ति, ते सर्वे तेषां स्वागतं वर्तते। भवन्तः सर्वे समागत्य भागं गृह्णन्तु इति प्रार्थये। इदानीम् अलं विस्तरेण विरमामि। नमो नमः। धन्यवादाः। आचार्य मनीष महोदयः। धन्यवादाः। उपेन्द्र तिवारी महाभागाः। का गलत बोले हम। अधुना अस्य संस्कृत महोत्सवस्य उद्घाटन समारोहस्य मुख्यातिथयः सन्ति। ते इदानीं मन्ये नागताः। वयं प्रतीक्षामहे इदानीम् अस्माकं इदानीं ते नागताः इति मन्ये। इदानीम् अत्र न दृश्यन्ते। अस्तु, वयं प्रतीक्षामहे। यदा ते आगमिष्यन्ति तेषां व्याख्यानम् अत्र स्यात्। एतदर्थं वयम् इदानीं प्रतीक्षामहे। एकवारं प्रयासश्च अस्माभिः क्रियते यत् कुत्र बाधा अस्ति, बाधते वा। कार्यक्रमस्य आध्यक्षं निर्वहन्ति आचार्याः डॉक्टर रामसुन्दर दास महाभागाः। तेपि इदानीं न समागताः इति मन्ये। अत्र इदानीमेव सूचना प्राप्ता यत् ते 10 निमेषानन्तरमेव अत्र आमुखपटले अस्माकं ते आगमिष्यन्ति। आगताः मन्ये। महतो हर्षस्य विषयोऽयं यत्
छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन आयोज्यमाने अस्मिन् 15 दिवसात्मक संस्कृत महोत्सवस्य उद्घाटन समारोहे अत्र सर्वेषां विदुषां स्वागतीकर्तुम् अनेन जनेन अवसरो लब्धः। अत्र समुपस्थितानां सर्वेषां विदुषीणां प्रतिभागिनां च संस्थान पक्षतः राज्य पक्षतश्च हार्दं स्वागतं व्याहरामः। अत्र सर्वेषां सौकर्याय प्रतिपत्ति सौकर्याय च हिंदी भाषामेव अवलंब्य अहम भाषिष्ये। बड़े हर्ष का विषय है कि 15 दिवसात्मक संस्कृत महोत्सव के इस उद्घाटन समारोह में मुख्यातिथि के रूप में विराजमान गुरु घासीदास केंद्रीय विश्वविद्यालय के यशस्वी कुलपति माननीय आदरणीय प्रोफेसर आलोक चक्रवाल महोदय जी पधार चुके हैं। आपका हम हृदय से स्वागत करते हैं, अभिनंदन करते हैं इस संस्थान में। सर, माननीय कुलपति जी के चरणों में मैं निवेदन करना चाहता हूं कि छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थान भारतवर्ष में संस्कृत के विकास के लिए कार्य कर रहा है। उसके साथ साथ भी हम ऐसे विद्वानों को भी सम्मानित करते हैं जो दुर्गम स्थल में भारतीय संस्कृति का प्रचार प्रसार कर रहे हैं। इस वर्ष इसी क्रम में हम इस महोत्सव के उद्घाटन अवसर में भारत भूटान क्षेत्र में, भारत भूटान के जो सीमावर्ती क्षेत्र हैं वहां पर भारतीय संस्कृति के प्रचार प्रसार के लिए जो प्रयास कर रहे हैं विद्वानद्वय आचार्य श्री द्वारिकानाथ झा जी एवं श्री धर्मेंद्र पाठक महोदय जी, इन दोनों विद्वानों का छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थान सम्मान करती है। और मैं कुलपति जी से आग्रह करता हूं, निवेदन करता हूं कि इन दोनों विद्वानों का वर्चुअली आप सम्मान पत्र के द्वारा सम्मान करें और हमें अनुग्रहित करें, तथा आप अपने आशीर्वचन से हम सभी को उद्बोधन करें, कृतार्थ करें। माननीय यशस्वी कुलपति महोदय आदरणीय प्रोफेसर आलोक चक्रवाल जी। नमस्कार। मुझे इस कार्यक्रम में आपने आमंत्रित किया, पहले तो आप लोगों का खूब खूब धन्यवाद करता हूं। इनफैक्ट वास्तविकता ये कि मेरे 2 पैरेलल कार्यक्रम चल रहे हैं, तो बहुत थोड़े क्षणों के लिए मैं आपके साथ जुड़ पाया हूं। जिन 2 महाविद्वानों की बात आपने कही उनको मेरा अभिनंदन है, खूब खूब उनका स्वागत है, और आपकी संस्थान की तरफ से जो उनको प्रशस्ति पत्र दिया जा रहा है उसका मैं अनुमोदन करता हूं। संस्कृत भाषा के क्षेत्र में छत्तीसगढ़ में जो आप लोग कार्य कर रहे हैं वो अति सराहनीय है, और आपके लिए आने वाला समय छत्तीसगढ़ के लिए संस्कृत भाषा के क्षेत्र में होने वाले सभी कार्यों के लिए मैं दिल से अपनी शुभकामना देता हूं। साथ ही गुरु घासीदास विश्वविद्यालय अगर आपके इस कार्यक्रम में कहीं भी किसी भी प्रकार का सहयोग कर पाया तो हमें इसमें हर्ष होगा। यह जो छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थान की तरफ से श्री धर्मेंद्र पथिक जी को मैं नाम तो नहीं पढ़ पा रहा हूं, मगर उनको मेरा अभिनंदन है जो आप प्रशस्ति पत्र दिखा रहे हैं। धर्मेंद्र पाठक जी, तो उनको मेरी शुभकामनाएं खूब सारी, दूसरे विद्वान को भी मेरी खूब सारी शुभकामनाएं, और आगे भी मैं भविष्य में आपसे सभी प्रकार के कार्यों में जुड़ता रहूंगा। जहां कहीं मेरी आवश्यकता होगी आप मुझे याद करिएगा। आज थोड़ी असुविधा है
इसलिए आपसे क्षमा चाहता हूं और आपसे अनुमति चाहूंगा कि आप मुझे इस कार्यक्रम में से निकलने की अनुमति दें। धन्यवाद सर, आपने हमें अवसर दिया, वही हम लोगों के लिए अत्यंत सौभाग्य का अवसर है और आपने समय दिया, इसके लिए बहुत बहुत धन्यवाद जी। आपका। आशीर्वचन हम सुनते रहें और अन्य कार्यक्रमों में। धन्यवाद सर। धन्यवाद। एतदनन्तरम् अस्य कार्यक्रमस्य ध्वनिः आयाति। अस्य कार्यक्रमस्य विशिष्टातिथयः सन्ति अस्माकं मातृकल्पाः, वैयाकरणाः, आचार्याः, प्रोफेसर दीक्षित पुष्पा महाभागाः प्रार्थ्यन्ते। इदानीम् अत्र अस्मिन् आमुखपटले समागत्य तत्र अस्मान् उद्बोधयन्तु इति आचार्याः दीक्षित महाभागाः। ध्वनिः श्रूयते? आम्। अस्य कार्यक्रमस्य सम्मान्याः अध्यक्ष महाभागाः सन्ति न वा इति अहं न जाने, तथापि यदि सन्ति तर्हि तेषां कृते सम्बोधनं वर्तते मदीयम्। अथ च ये मुख्यातिथयः सन्ति ते तु गता एव, अतः ये विराजन्ते अस्य कार्यक्रमस्य आयोजकाः, अन्ये च सहायकाः, अथ च सुधीजनाः ये उपस्थिताः सन्ति अत्र, तान् एव उद्दिश्य अहं वच्मि, किन्तु सम्बोधनं तु वर्तते तेषाम् अध्यक्षाणां कृते एव। राष्ट्रमिदम् अस्माकं भारतं विश्वस्य मूर्धनि विराजते, विराजते स्म इति वक्तव्यम्। विराजते न विराजते अत्र तु सन्देहः वर्तते, किन्तु विराजते स्म इत्यत्र नास्ति कश्चन सन्देहः, यतो वर्तन्ते प्रमाणानि तत्र तद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। इदं राष्ट्रम् अस्माकं विश्वस्य प्राचीनतमं शिक्षाकेन्द्रम् आसीत्। अत्रत्याः संस्कृतिः अपि प्राचीनतमा वर्तते। अस्मिन्नेव राष्ट्रे सृष्टिरचना यदा अभूत् तदा प्रथमः सूर्योदयः अस्मिन्नेव राष्ट्रे सञ्जातः। यदा विश्वस्मिन् विश्वे जनाः स्वीयं शरीरं वस्त्रेण आच्छादयितुमपि न जानन्ति स्म, भोजनं पक्त्वा अपि भोक्तुं न जानन्ति स्म, तदानीन्तने काले अस्माकम् अस्मिन् राष्ट्रे भारते वेदसदृशाः ग्रन्थाः ऋषिभिः दृष्टाः। अथ च एकं तत्त्वं यद् वर्तते, विश्वस्मिन् विश्वे यत् एकं चित् तत्त्वं वर्तते, तस्य उद्घोषणमपि अस्मिन्नेव राष्ट्रे ऋषिभिः कृतं। शृण्वन्तु विश्वे अमृतस्य पुत्राः आये धामानि विश्वानि तस्थुः, वेदाहमेकं पुरुषं महान्तम् आदित्यवहनं तमसः परस्तात् तमेव विदित्वा मृत्युमेति नान्यः पन्था विदिते नायते। तर्हि इयम् अस्माकं संस्कृतिः प्राचीनतमा वर्तते, अस्माकं राष्ट्रं प्राचीनतमं वर्तते। अथ च केन हेतुना प्राचीनतमं वर्तते इत्यपि अस्माभिः अवश्यमेव बोद्धव्यं ज्ञातव्यं च। सर्वेपि सुखिनः सन्तु, स्वस्त्यस्तु विश्वस्य। एतत् अवश्यमेव ज्ञातव्यं, यदि अस्माकं वर्तते यो धर्मः सनातनो धर्मः, सनातनो वैदिको धर्मः, तमतिरिच्य नासीत् कोऽपि धर्मः तदानीन्तने काले। एते सर्वे धर्मास्तु अर्वाचीना एव, ते किमपि न जानन्ति। ये विश्वस्य एकत्वं न जानन्ति, ते किमपि न जानन्ति। सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। तो आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। एकं तत्त्वम् अस्माकं राष्ट्रे ऋषिभिः दृष्टम्, अथ च विश्वस्य एकत्वम् अनुभूतं। तत्कृते शास्त्राणि अपि विरचितानि, तत्कृते कीदृशः वर्तते उपायः सोऽपि प्रदर्शितः। सः उपायस्तु अस्माकं शिक्षायाः विषये आसीत्। अद्यतनीया शिक्षा वर्तते
तत्र न नीतिर्वर्तते, न न्यायः वर्तते, न तर्को वर्तते, न चरित्रं वर्तते, किमपि न वर्तते अद्यतनी या शिक्षा। तर्हि अस्माकं ईदृशी दुर्दशा कथं सञ्जाता? एतदेव एतादृशेषु समारोहेषु विचारणीयं वर्तते। अथ च अस्य उपायाः अपि अत्र चिन्तनीयाः। कथं पुनः अस्माकं लुप्तं विलुप्तं गौरवं पुनः अधिगतं स्यात्? अथ च केन कारणेन इदं सर्वं विलुप्तं, केन कृतं? एतस्य चिन्तनमपि अद्यत्वे कोऽपि न करोति। यतः शतवर्षाधिकादपि कालः मध्ये व्यतीतः। तर्हि अस्माकं राष्ट्रे ऋषिभिः या व्यवस्था स्थापिता आसीत्, एतादृशं चिन्तनं कुत्रापि नासीत्। समाजस्य विभाजनं चतुर्षु वर्णेषु, कथञ्च गुणकर्मानुसारेण। अथ च मनुष्यस्य यद् आयुः वर्तते तस्य परिकल्पनं कृतं 100 वर्षाणि। तस्य आयुषा 4 विभागाः कृताः। ब्रह्मचर्याश्रमे स्थित्वा, ब्रह्मचर्ये स्थित्वा एव विद्याध्ययनं भवति स्म। पुनश्च वेदानधीत्य वेद उद्वौ वेदं वापि यथाक्रमम् अविलुप्त ब्रह्मचर्यो गृहस्थाश्रमम् आविशेत्। तर्हि ब्रह्मचर्ये स्थित्वा विद्याध्ययनम्, अथ च अविलुप्त ब्रह्मचर्येण जनेन गृहस्थाश्रमे प्रवेशः। तेन गृहस्थाश्रमेण तत्र स्थित्वा गृहस्थाश्रमे तस्य गृहस्थाश्रमस्य के सन्ति आदर्शाः, किमासीत् प्रयोजनं, कानि सन्ति कर्तव्यानि? तत्र एकस्मिन् एकः यः गृहस्थाश्रमः आसीत् अस्माकं राष्ट्रे, तमेव आश्रित्य त्रयाणाम् आश्रमाणां परिपोषणं क्रियते स्म। तेनैव तर्हि गृहस्थाश्रमस्य प्रयोजनं भोगः नासीत्, यद् अद्यत्वे दृश्यते। एतत्तु अस्माकं राष्ट्रस्य संस्कृतेः विषयो नासीत्। ब्रह्मचर्याश्रमे स्थित्वा विद्याध्ययनं, गृहस्थाश्रमे स्थित्वा निखिलराष्ट्रस्य कृते ये 3 आश्रमाः आसन् तेषां परिपोषणम्। अस्य राष्ट्रस्य शिक्षा शासनेन न सञ्चाल्यते स्म। तादृशः आसीत् कश्चन अयम् उपायः शिक्षायाः, यत्र समाजस्य भिक्षया समाजस्य शिक्षा भवति स्म। समाजस्य येऽपि गृहस्थाः आसन् तेषां भिक्षया निखिलराष्ट्रस्य शिक्षायाः व्यवस्था। तत्र शासनस्य नासीत् कश्चन योगः, नासीत् काचन अपेक्षा शासनस्य। तत्र विद्यालयेषु ये आचार्याः आसन्, ते आचार्याः कीदृशाः आसन्, शिष्याश्च कीदृशाः आसन्? शिष्यास्तु ब्रह्मचर्ये स्थित्वा समग्र अनुशासनेन विद्याध्ययनं कुर्वन्ति स्म। आचार्याश्च सत्यवाक् धृतिमान् दक्षः सर्वभूतदयापरः आस्तिको वेदनिरतः शुचिराचार्य उच्यते। आचिनोति शास्त्रार्थम् आचार्ये स्थापयत्यपि स्वयमाचरते यश्च आचार्यस्य निगद्यते। एतादृशाः आचार्याः ते कुम्भीधान्यकाः, कुसूलधान्यकाः वा, तेषां गृहे धनस्य सङ्ग्रहो नासीत् आचार्याणां कृते किमपि वेतनं, नासीत् च शिष्याणां कृते, छात्राणां कृते कश्चन शुल्कः। छात्राणां कृते शुल्कः नासीत्, आचार्याणां कृते वेतनं नासीत्। तथापि एतादृशाः उच्चचरित्रसम्पन्नाः अध्येतारः नचिकेतासदृशाः, प्रह्लादसदृशाः, ध्रुवसदृशाः, रामसदृशाः, एतादृशाः चरित्रसम्पन्नाः जनाः अस्मिन् एव राष्ट्रे अभूवन्। अस्य राष्ट्रस्य चरित्राणां तुलना नास्ति। कुत्रापि एतादृशानि चरित्राणि द्रष्टुं न शक्यन्ते।
एतादृशचरितसम्पन्नाः जनाः अस्माकं राष्ट्रस्य शिक्षया एव प्रादुर्भूताः, तस्मात् एव शिक्षायाः एव प्रसूताः वर्तन्ते। सा शिक्षा कीदृशी आसीत्, अद्यत्वे शिक्षा कीदृशी अस्ति, एतयोर्मध्ये वर्तते यत् महदन्तरं, तस्य विज्ञानं यावत् अस्माकं न स्यात् तदा अस्माकं कृते कर्तव्यस्य निश्चयोऽपि न स्यात्। इदानीं सर्वं खलु शासनमुखापेक्षी वर्तते। यत् किमपेक्षते तत् सर्वं शासनं करोतु, शासनेन न कृतं न तु शासनं करिष्यति। शासनं न करिष्यति तु सर्वे भवन्तः जानन्ति। संस्कृतस्य कृते शासनं किमपि करिष्यति एतत् तु नैव सम्भवति। आदौ गुरुकुलानि आसन्, गुरुकुलानि तु वनमध्ये अरण्ये भवन्ति स्म अथवा नगरात् दूरे वर्तन्ते स्म, किन्तु अनन्तरं भगवता शंकराचार्येण मठानां स्थापना कृता। मठे भगवतो विग्रहः वर्तते, अथ च तस्मिन्नेव मठे अस्माकं विद्यालयाः आसन्। अस्माकं शिक्षा मठेषु आसीत्, अतः सच्छात्रो मठः इति उच्यते। यत् छात्राः वसन्ति तस्य मन्दिरस्य एव संज्ञा वर्तते मठः इति। आङ्ग्लशासकैः इदं दृष्टं यद् अस्माकं राष्ट्रे ये तेजस्विनः सन्ति युवानः, एतादृशं तेजः कुतः समायाति, एतादृशं तेजः अस्माकं शास्त्राणाम् अध्ययनेन आयाति, नान्यः वर्तते कश्चन उपायः। तैः इदं चिन्तितम्, एतत् तु सर्वैः एव ज्ञातव्यमेव, अस्माकं सर्वेषां ज्ञानविषयः अयं स्यादेव। तैः चिन्तितम्, अस्माकं ये क्रान्तिवीराः आसन्, अस्माकं ये विद्वांसः आसन्, तान् दर्शं तैः चिन्तितम्, एतादृशस्य तेजसः प्रसवित्री येषां या शिक्षा वर्तते, अस्य शिक्षायाः यावत् समूलोच्छेदः न भवेत्, न कृतः स्यात्, तावत् पर्यन्तम् अस्माभिः इदं राष्ट्रं परतन्त्रं भवेत् इत्यपि कर्तुं न स्यात्। अस्य राष्ट्रस्य पारतन्त्र्यं यदि अस्माकं वाञ्छनीयं वर्तते, तदा एतेषां या शिक्षा वर्तते तस्याः समूलोच्छेदः अवश्यमेव भवेत्। अतः एतत् कार्यं तैः संविधानमाश्रित्य कृतम्। प्रायेण 19 शताब्दी मध्ये अस्माकं राष्ट्रे प्रायेण 7.5 लक्षसंख्याकाः विद्यालयाः आसन्। 7.5 लाख गुरुकुल हमारे राष्ट्र में थे और लगभग इतने ही गांव थे। कब? 1850 में, 19वीं शताब्दी में। और राष्ट्र की साक्षरता 90% से अधिक थी। किंतु एतेषां विद्यालयानाम् उच्छेदः कथं कर्तुं स्यात् शासनेन, यतः इमे विद्यालयाः शासनेन न सञ्चाल्यन्ते स्म। शासनेन सञ्चालनं नास्ति विद्यालयानां, तर्हि शासनेन उच्छेदः कथं कर्तुं स्यात्? यावत् पर्यन्तम् एतेषाम् उच्छेदो न स्यात् तावत् पर्यन्तम् अस्मिन् राष्ट्रे तेषाम् आधिपत्यस्य स्थायित्वमपि न स्यात्। अस्मिन् राष्ट्रे तेषाम् आधिपत्यं सदा सर्वदा भवेत्। एतत् कृते संस्कृत विद्यालयानाम् उच्छेदः आवश्यक एव आसीत्। अतः तैः संविधानमाश्रित्य संविधाने संशोधनानि कृतानि, यत् संस्कृतशिक्षायाः नास्ति कापि आवश्यकता अस्य राष्ट्रस्य। संस्कृतविद्यालयाः ये सन्ति, येपि सर्वे विद्यालयाः संस्कृतविद्यालयाः आसन्, अन्या शिक्षा नासीत्। मुगलशासकैः तादृशाः केचन विद्यालयाः न स्थापिताः, न अस्माकं शिक्षामध्ये केचन कानिचित् परिवर्तनानि कृतानि। एतत् सर्वं तु आङ्ग्लशासकैः एव कृतम्। तर्हि संस्कृतशिक्षायाः अवैधानिकत्वं, विद्यालयानाम् अवैधानिकत्वं तैः उद्घोषितं।
अथ च ये विद्यालयाः आसन् यानि गुरुकुलानि आसन् तेषां सञ्चालनं समाजस्य भिक्षया भवति स्म, तर्हि सा भिक्षापि तैः निरुद्धा। कोऽपि अन्नदानं न करोतु, कोऽपि धनदानं न करोतु मठेषु। यदि धनदानं न स्यात्, अन्नदानं न स्यात्, तदा इमे किं कथं जीविष्यन्ति? तर्हि अन्नदाने धनदानेपि तैः प्रतिबन्धः विहितः। तेन सर्वे विद्यालयाः उच्छिन्ना, तेषां मूलमेव तैः उच्छिन्ना, मूलमेव समूलम् उत्पाटितं। तत्सर्वम् अस्माकं यदासीत् चिन्तनम्, अस्माकम् आसीत् यः शिक्षावृक्षः, स तु समूलमुन्मूलितः तैः आङ्ग्लैः। अथ च ये आचार्याः आसन् तेषां कृते नासीत् काचन जीविका। यैः शुल्कं विना, वेतनं विना, केवलं तपःसमाधाय यैः महते तपसि स्थित्वा यैः अस्य राष्ट्रस्य या वर्तते अस्माकं राष्ट्रस्य या यो निधिः आसीत्, यस्येवधिः आसीत्, तस्य संरक्षणं कृतं यैः आचार्यैः। तेषां कृते नासीत् काचन वृत्तिः, तेषां वृत्तिः उच्छिन्ना। अथ च ये छात्राः आसन् तेषां शास्त्राणाम् अध्येतारः, तेषां कृतेपि नासीत् काचन वृत्तिः। अथ च एतेषां गुरुकुलानाम्, एतेषां विद्यालयानाम् उन्मूलनं विधाय तैः कान्वेंट विद्यालयाः बहिः, मठात् बहिः स्थापिताः। तत्र ये अधीतिनः आसन् तेषां कृते शासकीय सेवासु अवसरः आसीत्। ये सप्तमी कक्षामेव उत्तीर्य ततः निर्गच्छन्ति स्म, तेषां कृते शासकीय सेवा आसीत्। किन्तु ये पण्डिताः आसन्, सर्वेषां शास्त्राणां निष्णाताः ये आसन् पण्डिताः, तेषां कृते नास्ति किमपि कार्यं। तेषां महान् अनादरः कृतः तैः। अस्माकं विद्यालयः तैः दग्धाः। ये आचार्याः आसन् तेषां हस्तौ तेषां हस्ताः कर्तिताः। अतः एतावत् नाना उपायैः, विविधैः उपायैः तैः अस्माकं विद्यालयाः समूलमुन्मूलिताः। अथ च यदा विद्यालयाः तत्र उन्मूलिताः, तर्हि किम् आसीत्, किम् अवशिष्टं? तत्र मन्दिरम् अवशिष्टं। विद्यालयविहीनः यः देवालयः वर्तते तस्य मन्दिरस्य संज्ञा अस्माभिः दीयते। इमानि मन्दिराणि न त्रेतायुगे आसन्, न द्वापरयुगे आसन्, न सत्ययुगे आसन्, न कलियुगे आसन्। एतादृशानि मन्दिराणि इदानीम् आसन्, इदानीम् उद्भूतानि। येषां किं प्रयोजनमेव नास्ति। यस्मिन् मन्दिरे, यस्मिन् मठे संस्कृतशिक्षा न भवति, संस्कृतविद्यालयाः न सन्ति, तानि मन्दिराणि निष्प्रयोजनानि, तेषां किं प्रयोजनं न वर्तते। अस्माकं वर्तते कर्तव्यम्। अस्माकम् इत्युक्ते के? अस्माकं ये संस्कृतस्य अध्येतारः सन्ति, अथ च ये मठाधीशाः सन्ति। मठाधीशाः मठे धनं केन हेतुना दीयते स्म? मठे धनस्य दानं संस्कृतशास्त्राणां संरक्षणाय एव दीयते स्म। अद्यापि यद् धनं दीयते मठेषु, अथ च ये उद्भूताः नानाविधाः कथावाचकाः, तैः अपि संस्कृतशास्त्राणां महती हानिः कृता। तैः अपि संस्कृतशास्त्राणां मूलानि उन्मूलितानि। ये कथावाचकाः सन्ति तेभ्यः किमर्थं प्रदीयते धनं? शास्त्राणां रक्षणार्थं। धर्मस्य ज्ञानं तु शास्त्रेण एव भवति। धर्मस्य ज्ञानम् एवं नर्तनेन गानेन च न भवति। ये आसन् ब्राह्मणाः, धर्मेणाधिगतो यैस्तु वेदस्तपरिब्रह्मणः ते शिष्टा ब्राह्मणा ज्ञेया श्रुति प्रत्यक्ष हेतवः ते ब्राह्मणा इदानीं न दृश्यन्ते। अथ च उपायः को वर्तते? उपायस्तु वेदे प्रत्यक्षेण अनुमित्या वा यस्तु उपायो न विद्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदः। तर्हि वेदाध्ययनं न भवति,
ये विद्यालयाः सन्ति, ये आधुनिक विद्यालयाः सन्ति, एतैः विद्यालयैः न तु राष्ट्रस्य रक्षा सम्भवति, न एतैः विद्यालयैः धर्मस्य रक्षा सम्भवति, न एतैः विद्यालयैः शास्त्राणां रक्षा सम्भवति। एते ये विद्यालयाः सन्ति एतैः किमपि कर्तुं न शक्यते, कापि आशा न वर्तते। यतः अत्र यद् अध्याप्यते तद् अस्माकं शास्त्राणां वस्तु एव नास्ति। एतेन अध्ययनेन न तु शास्त्रस्य रक्षा भविष्यति, न राष्ट्रस्य रक्षा भविष्यति। शास्त्राणाम् अपरिरक्षणेन राष्ट्रम् अपरिरक्षितं भवति इति तु सन्देशो वर्तते चाणक्य महाभागस्य। शास्त्राणां रक्षणं न स्यात्, राष्ट्रस्य च रक्षणं स्यात् इति तु असम्भवी एव। अतः धनस्य अभावो नास्ति। मठेषु वर्तते अपरिमितं धनं। ये कथावाचकाः सन्ति, अस्माकं ये जनाः सन्ति, हिन्दुजनाः, ते तु नाना बाबा मध्ये वित्युनाः विभक्ताः। ते धनं ददति। किमर्थं ददति? धर्मरक्षणाय। धर्मस्य रक्षा कथं स्यात्? नर्तनेन गानेन कर्तुं शक्यते किं धर्मस्य रक्षा? नैव सम्भवति। किन्तु ते न जानन्ति, ते वराकाः किमपि न जानन्ति। ते तु धनदानं कुर्वन्ति, किन्तु तस्य धनस्य उपयोगः कः? तस्य धनस्य उपयोगः शास्त्राणां रक्षणाय न भवति। तेन धनेन तेषामेव समृद्धिर्जायते। ये कथावाचकाः सन्ति, के सन्तु कथावाचकाः? ये संस्कृतं न जानन्ति, ये शास्त्रं न जानन्ति। व्यासपीठे ते विराजन्ते, तैः व्यासकृतं ये विराजन्ते व्यासपीठ मध्ये, तैः व्यासकृतः एकोपि ग्रन्थो नाधीतः भगवता वेदव्यासेन। वेदस्य विभागः कृतः। महाभारत सदृशः ग्रन्थो विरचितः, अस्माकम् इतिहासग्रन्थः। अथ च तैः पुराणानि रचितानि। व्यासानां परंपरा आसीत् काचन एवं खलु श्रूयते, तथापि सर्वाणि पुराणानि व्यासेन एव रचितानि अथवा व्यासैः रचितानि। ये वेदं न जानन्ति, महाभारतं न जानन्ति, यैः वेदो नाधीतः, यैः महाभारतं नाधीतं, यैः पुराणानि नाधीतानि, यैः वेदांगं व्याकरणं नाधीतं, ये संस्कृतं वक्तुमपि न जानन्ति, येषां कृते नास्ति राष्ट्रं प्रति किमपि कोऽपि भावः, येषां जीवने धनं व्यतिरिच्य नास्ति किञ्चित् लक्ष्यं, ते कथावाचनं कुर्वन्ति। अथ च मठे यद् धनं प्रदीयते, मठेषु यद् धनं प्रदीयते, तस्य धनस्य उपयोगोऽपि संस्कृतशिक्षणाय न भवति। एते द्वे कारणे महत्त्वेन वर्तेते। एते द्वे, एकं तु लक्ष्यविहीनं मंदिरम्, अथ च ये सन्ति कथावाचकाः, तत्रत्यं धनम्। अस्य धनस्य उपयोगः संस्कृतशिक्षणाय स्यात्। पुराकाले ये व्यासाः आसन्, पुराकाले व्यासेन तु पुराणं विरचितं, व्यासैः तु पुराणानि विरचितानि। अथ च तेषां पुराणानां यत् आसीत् लक्ष्यं, पुराणानां प्रसारः केन कृतम्? एतेषां पुराणानां प्रसारः केन कृतः? तत् ते आसन् सूताः। व्यासैः पुराणविरचनं, सूतैश्च पुराणानां प्रचारः निखिलेऽस्मिन् राष्ट्रे क्रियते स्म। कथं क्रियते स्म? तेषां कृते नास्ति किञ्चित् वेतनं नास्ति। ते राष्ट्ररक्षणाय स्वीयं जीवनं समर्प्य इदं कार्यं कुर्वन्ति स्म। एतादृशी व्यवस्था अस्माकं ऋषिभिः कारिता। सा व्यवस्था तु उच्छिन्ना, किन्तु इदानीन्तने किं वर्तते, तत्रैव स्थित्वा अस्माभिः चिन्तनीयं स्यात्, वयं किं कुर्मः येन राष्ट्र अस्माकं शास्त्राणां प्रतिष्ठा पुनः स्यात्। शासनं तु न करिष्यति इति मत्वा सर्वे खलु उपायाः चिन्तनीयाः। तर्हि
ये विषयाः विद्यालयेषु अध्याप्यन्ते तत्र संस्कृतमपि किञ्चित् अध्याप्यते। किम् अध्याप्यते इति सर्वे जानन्ति, केन अध्याप्यते इति सर्वेपि जानन्ति। एतादृशेन संस्कृताध्ययनेन न राष्ट्रस्य रक्षा सम्भवति, न अनेन शास्त्रस्य रक्षा सम्भवति। यस्य राष्ट्रस्य शिक्षायाः संरक्षणं धनं विना तपस्विभिः ब्राह्मणैः कृतम्। अद्य ये प्रोफेसर नामधेयाः उत्पन्नाः शिक्षकाः, ये लक्षाधिकं वेतनम् अधिगत्यापि तेषां न वर्तते कोऽपि सम्बन्धः छात्रैः सह। इयं नास्ति अस्माकं शिक्षा व्यवस्था। सा शिक्षा व्यवस्था पुनः कथं संरक्षिता स्यात् एतदेव स्यात् प्रयोजनम्। अस्माकं ये कार्यक्रमाः भवन्ति, अस्माभिः ये प्रयत्नाः क्रियन्ते, तेषां फलं किं स्यात् इत्यपि अस्माभिः आदौ एव चिन्तनीयं स्यात्। मैकाले सदृशैः धूर्तैः अस्माकं गुरुकुलानि तु ध्वंसितानि एव, दग्धानि एव। संस्कृताध्ययनं तु प्रतिबन्धितमेव। एतेषां कुचक्रेण भारते संस्कृतविहीना इयं या शिक्षा पिशाची पद्मधत्त, यया उच्चशृङ्खलाः, निर्मर्यादाः, व्यभिचारताः, स्वार्थनिरताः, अनेकचित्त विभ्रान्ताः, धर्माधर्मशून्याः, विद्याविहीनाः, निर्गन्धा एव केषुकाः संस्कृतं विनैव आत्मनो जीवनं धन्यं मन्यमानाः, संस्कृतं विनैव आत्मानं शिक्षितम् उद्घोषयन्तः, वर्णमातृकाक्रमम् अपि अजानन्तः महत्पदं प्राप्नुवन्तः। संस्कृतं न जानन्ति, अक्षरमपि न जानन्ति, अक्षरो वर्णोच्चारणमपि न जानन्ति, तथापि महत्पदम् अधिगच्छन्ति। एतादृशाः जनाः अस्मिन् राष्ट्रे वर्तमानाः सन्ति। तेषां चिन्ता विषयः नास्ति, संस्कृतं तेषां चिन्तायाः विषयो न वर्तते। ये स्वीयं सारस्वत निधिमपि न जानन्ति, ये पाणिनेः नामपि न जानन्ति। मया उक्तः एकः अधिकारी, अहं पाणिनिम् अधिकृत्य किमपि कार्यं करोमि, ते उक्तवान् कोऽस्ति पाणिनिः, अयं पाणिनिः का किं भवति पाणिनिः। तर्हि एतादृशाः जनाः महत्सु पदेषु विराजन्ते, स्वीयं सारस्वतनिधिं न जानन्ति। अस्माकं सारस्वतनिधेः रक्षणम् एव अस्माकं जीवनस्य प्रयोजनं वर्तते। यदा उपनयनं भवति स्म छात्राणाम्, इदानीमपि भवति, किन्तु तस्य किमपि प्रयोजनमेव नास्ति। किन्तु पुराकाले उपनयनानन्तरं यदा छात्रस्य कृते लक्ष्यं किं निर्धारितं भवति स्म, अस्माकं राष्ट्रस्य शेवधिः वर्तते। यथा अग्ने त्वं देवानां निधि यो यज्ञः तस्य यथा त्वं निधिपः, तथैव अहमपि मनुष्याणां निधि वर्तते यो वेदः तस्य निधिपः भूयासम्। शिक्षायाः उद्देश्यम् आसीत् अस्माकं सारस्वतनिधेः संरक्षणम् इदमेव। किन्तु अद्यत्वे तु तर्हि जीविकायाः कृते किम् आसीत्? जीविकायाः कृते वर्णव्यवस्थया सर्वेषां जीविका सुरक्षिता एव आसीत्। जीविका कृते शासनस्य आवश्यकता नासीत् कस्यापि कृते। तर्हि सर्वं खलु उच्छिन्नं, सर्वं खलु समूलमुत्पाटितं, तन्मध्ये स्थित्वा अस्माभिः किमपि करणीयम्। अयं तु हर्षस्य विषयो वर्तते यद् अस्याः संस्थायाः अध्यक्षपदे विराजन्ते ये मनीष शर्मा महाभागाः, ते संस्कृतज्ञाः सन्ति, ते वैयाकरणाः सन्ति, ते संस्कृतस्य कृते चिन्तयन्ति, तेषां हृदये वर्तते पीडा संस्कृतस्य कृते। एतादृशाः कथावाचकाः यदि स्युः, एतादृशाः संस्कृतस्य कृते चिन्तकाः यदि स्युः, तर्हि अवश्यमेव किमपि कार्यं कर्तुं शक्यते। तर्हि अस्माकं राष्ट्रम् अन्यानि च राष्ट्राणि, अस्माकं राष्ट्रं भारतम्, अन्यानि च राष्ट्राणि यानि सन्ति, एतेषां मध्ये वर्तते को भेदः? अस्माकं राष्ट्रस्य संस्कृतिर्वर्तते तपः, विश्वस्य राष्ट्राणां संस्कृतिः वर्तते भोगः। तर्हि अस्माकं संस्कृतिस्तु तपः प्रधाना वर्तते, किन्तु अद्यत्वे सर्वं खलु मदीयं स्यात्
इदम मे भूयात् इदमद्य मया लब्धम इमं प्राप्से मनोरथम इदमस्ति इदमपि मे भविष्यति पुनर्धनम असौ मया हतः शत्रुरनिश्चये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी एतत् एव वर्तते अस्माकम् अद्यत्वे वर्तमानस्य समाजस्य चिन्ता विषयः। एतादृशी काले अस्माभिः किं करणीयम् अस्माभिः कथं करणीयम् इति महान् वर्तते चिंता विषयः। स किं वदति पश्यतु। अस्मिन् कराले काले अस्माभिः संस्कृतस्य कृते केवलं चिन्तनमेव न करणीयं, तत्कृते उपायाः अपि प्रवर्तनीयाः। दुष्करं नास्ति, दुष्करं किमपि नास्ति। अस्माकं धर्मशास्त्रे उक्तं यद् दुस्तरं यद् दुरापं यद् दुर्गं यच्च दुष्करं सर्वं तत् तपसा साध्यं तपो हि दुर्तिक्रम। वयं सर्वे तपस्विनः। अस्माकं संस्कृतिः तपप्रधाना संस्कृतिः वर्तते। अस्माकं लक्ष्यं वर्तते संस्कृतस्य संरक्षणं। यस्य राष्ट्रस्य चरित्रं न केवलम् अस्माकं शास्त्रैः गीतम्, अस्माकं शास्त्रैः तु गीतमेव। अहो अमीषां किमकारि शोभनं प्रसन्न येषां सुतः स्वयं हरिः यैः जन्म लब्धं भूय भारताजिरे मुकुन्द सेवोपैकं स्पृहायिनः। अथ च विष्णुपुराणे गायन्ति देवा किल गीतकानि धन्यास्तुते भारत भूमि भागे स्वर्गापवर्गास्पद मार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। तर्हि कथम् अद्य मनुष्यस्य जीवनस्य प्रयोजनं वर्तते, तस्य प्रयोजनस्य ज्ञानं जनानां हृदये पुनः पुनः उदेतु, एतादृशी चिंता अस्माभिः करणीया। कोऽपि न जानाति, सर्वे खलु पाश्चात्य संस्कृतिम् आश्रित्य भोगमेव आश्रित्य यथा नरी नृत्यन्ते यथा आचरन्ति तत्तु द्रष्टुम् अपि न शक्यते। अद्य जनानाम् आदर्शाः के सन्ति? यो यः श्रद्धः स एव सः इति वचनं वर्तते भगवतः। यथा यो वर्तते यस्य श्रद्धा विषयः कालान्तरेण तस्य चिन्तनेन मनुष्यः तथैव सम्भवति। अद्य अस्माकं राष्ट्रे ये युवानः सन्ति किं वृद्धाः अपि ये सन्ति, तेषाम् आदर्शः वर्तते कश्चन अभिनेता अथवा कश्चन खिलाड़ी, क्रिकेटर। दो आदर्श बचे हैं भारत के लोगों के सामने, या तो कोई अभिनेता या कोई खिलाड़ी। जो जिसको आदर्श बनाता है धीरे धीरे वही हो जाता है। ये सिद्धांत है, ये सिद्धांत है शास्त्र का। यो यः श्रद्धः स एव सः। भागवत में आता है, हमारे नवीन जी भागवत कहते हैं, सरस भागवत कहते हैं। ऐसे लोग भागवत कहें ना, हम चाहते हैं हमारे संस्कृत के सारे बच्चे भागवत कहें और ये इनका व्यापार छीने। लक्ष्यहीन जो भागवत करके संसार भारत का राष्ट्र का पूरा धन लूट रहे हैं और धन लूट के अपने भवन को 7 मंजिल 14 मंजिल बना रहे हैं बैठ करके, और संस्कृत के लिए एक अक्षर नहीं बोलते कथा में से। संस्कृत का कोई ज्ञान जिनको नहीं है, जो कहते हैं माता पिता हमारे यहाँ भिजवा दो, हम वृद्धाश्रम में सेवा करेंगे, हमको 21,000 रुपया दे। 10 पुत्र समो द्रुमः कहा कि 10 पुत्र के बराबर द्रुम है, तो बोले हमको 5,000 रुपया दे दो, हम पेड़ लगा देते हैं तुम्हारे लिए। तो सब लुटेरे हैं, जनता को लूटने वाले कथावाचक भरे पड़े हैं पूरी धरती पर। इन्होंने हमारी संस्कृत विद्या का बहुत उच्छेद किया। शासन ने किया है, अंग्रेजों ने किया है, और वर्तमान कथावाचकों ने किया है। ये हमारी श्रद्धा को लूटते हैं, ये हमारी श्रद्धा को भुनाते हैं, और जब पैसा ले जाते हैं तो संस्कृत के लिए क्यों नहीं काम करते? यदि ये सारे कथावाचक और सारे मठाधीश मिल करके, अकेले छत्तीसगढ़ में जो मठ हैं ये मिलके हमारे पूरे प्रदेश की संस्कृत शिक्षा को संभाल सकते हैं, किंतु संस्कृत शिक्षा तो एतेषां लक्ष्यमेव न वर्तते, एतेषां कार्यसूची मध्ये न वर्तते। तो कहाँ से हम करेंगे कार्य? केनचित् पुण्य योगेन मानुषम जन्म लभ्यते। बड़े पुण्य से भारत की धरती पर जन्म मिलता है। सर्व साधन संपन्ने जनाभे खंड नायके। तो इस अजनाभ खंड नायक इस वर्ष में बड़े पुण्य से लोगों को जन्म मिलता है। तो आज तो 130 करोड़ लोगों को जन्म यहाँ पर मिल चुका है भारत की धरती पर। तो ये क्या कर रहे हैं भारत के लिए, क्या सोच रहे हैं भारत के लिए? इनके लक्ष्य में कहाँ संस्कृत बैठी हुई है? तो थोड़े लोग मिलकर करेंगे, जितने हैं वो करेंगे। जिनके भीतर संस्कृत के लिए पीड़ा है, जिनके भीतर राष्ट्र के लिए पीड़ा है। संस्कृत के लिए पीड़ा नहीं है और राष्ट्र के लिए पीड़ा है, ये बात ही गलत है, ये हो ही नहीं सकता। क्योंकि संस्कृत हमारे राष्ट्र की पहचान है,
वेदादि शास्त्र हमारे राष्ट्र की पहचान है। इनको छोड़कर हम संस्कृत के लिए, राष्ट्र के लिए कुछ कर ही नहीं सकते, क्योंकि हमारे राष्ट्र की जड़ है, और जड़ को नहीं सींचोगे तो वृक्ष की रक्षा नहीं हो सकती। पत्तों को सींचने से वृक्ष की रक्षा नहीं होगी। छिन्ने मूले नैव पत्रम न शाखा। तो हम लोग जड़ को उखाड़ करके पत्तों को सींचने का जो कार्य कर रहे हैं, हमें इस पर प्रहार करना चाहिए। हमें विचार करना चाहिए कि संस्कृत वाङ्मय से रक्षा न क्रियते, राष्ट्र रक्षणा क्रियते, एतत्तु असंभवी एव वर्तते। संस्कृतस्य रक्षा स्यात् एतद् यत् संस्कृत वाङ्मयं वर्तते, एतद् वर्तते अस्माकं शेवधिः, अस्माकं सारस्वतो निधिः। अस्य रक्षणाय उपायाः शासनं विना अस्माभिः चिन्तनीयाः। ये मठाधीशाः सन्ति ते प्रणम्याः सन्ति, तदा सन्ति प्रणम्याः यदा ते संस्कृतस्य कृते किमपि कुर्वन्ति, किमपि चिन्तयन्ति। मठाधीशाः ये सन्ति अस्माकं प्रदेशे न सन्ति, किन्तु संस्कृतस्य कृते तेषां चिन्तनमेव, तेषां पादपूजनं क्रियते, तेषां कृते धनं प्रदीयते, तेषां कृते श्रद्धा प्रदीयते, किन्तु ते संस्कृतस्य किमपि कर्तुं नेच्छन्ति। यदि कोऽपि तत्र परामृशति तत्रापि ते न शृण्वन्ति। संस्कृतस्य कृते सर्वे अन्धा बधिराः वर्तन्ते। एतादृशि काले अस्माभिः किं कर्तुं स्यात्, कथम् अस्माकं प्रयासाः सफलाः स्युः, एतद् विचिन्त्य संस्कृतस्य कृते केचन उपायाः अस्माभिः अवश्यमेव चिन्तनीयाः। अस्माकं प्रयत्नास्तु स्युरेव। एकस्यैव शास्त्रस्य कृते स्वल्पं वर्तते मनुष्यस्य आयुः, एकैकस्यापि शास्त्रस्य अनन्तो वर्तते विस्तरः। एकस्यैव शास्त्रस्य कृते कृत्स्नम् आयुः किञ्चित्करं भवति। तदा सर्वेषां शास्त्राणां संरक्षणं, न्यायशास्त्रं विना बुद्धेः विकासो न भवति, साहित्यशास्त्रं विना मनसो विकासो न भवति। अस्माकं राष्ट्रे यदा विश्वस्मिन् अपि विश्वे किमपि नासीत्, तदा अस्माकं ऋषीणां अस्माकं ऋषयः समस्तं भूगोलं, समस्तं च खगोलं जानन्ति स्म। पृथ्वी परिक्रामति सूर्यम् इति विज्ञानम् आसीत्। यदा तेषां कृते पृथ्वी स्थालीवत् तश्तरी के समान थी, जिनके लिए जमीन और सूर्य परिक्रमा लगाते थे धरती की, उस समय हमारे ऋषियों ने इस बात की घोषणा की है कि ब्रह्मांड में जो धरती टिकी हुई है वो अपनी आकृष्ट शक्ति से टिकी हुई है। जब लोगों को गिनती नहीं आती थी, लाइन खींच खींच के गिनती बोलते थे, तो हमारे यहाँ परार्ध तक की संख्याएं यजुर्वेद में दी हुई। परार्ध तक संख्याएं, इतना बड़ा गणित का विज्ञान, खगोल का विज्ञान, भूगोल का विज्ञान, सप्तावरण, ये भूगोल का विज्ञान महाभारत भागवत में दिया जाता है। उसको सुनकर रोमांच हो जाता है। तो क्या जानते हैं ये? कुछ नहीं जानते। ये नाचने गाने की संस्कृति और इसी को महत्व बताना, इसी के प्रति महत्व बुद्धि, ये लोगों को जनमानस जब तक नहीं बदलेगा तावत् पर्यन्तम अस्माभिः ये उपायाः सन्ति क्रियन्ते, तेषां कथं तैः फलोत्पत्तिः स्यात् इति अस्माभिः अवश्यमेव विचिन्तनीयम्। भवद्भिः अयं कार्यक्रमः आयोजितः संस्कृतस्य कृते पक्षात्मकः कार्यक्रमः इति सर्वथा प्रशंसनीयो वर्तते भवतां प्रयासः। भवतां सर्वेषां कृते अहं शुभाशिषः प्रदाय विरमामि इत्येव, यथा मत्कृते एतावान् एव कालः भवद्भिः निर्धारितः आसीत्। धन्यवादाः आचार्याः। महद्विशिष्टं व्याख्यानमासीत् एतस्याः मातृकल्पायाः। अत्र वयं श्रुत्वा कृतकृत्याः अभूम इति। एतदनन्तरम् अस्य कार्यक्रमस्य ये अध्यक्षाः सन्ति ते इदानीन्तनोपि नागताः। एतदर्थम् अधुना कालः अतीतः इति मन्ये, तस्मात् अस्य कृते एव मदीयमिदं निवेदनम् आसीत्। आमाम्, तर्हि श्रावयितव्यः। आम्, सर्वे इदानीं श्रूयन्ते, सर्वत्र अस्य प्रसारणं च भवति इदानीम्। अधुना
छत्तीसगढ़ ते संस्कृत छत्तीसगढ़ राज्य मध्ये सर्वं खलु कर्तुं पारयन्ति तेषां आम्। वर्तते तादृशं पदम् अथ च तादृशी सम्पत्तिः सर्वं खलु वर्तते, किन्तु संस्कृतस्य कृते चिन्तनं नास्ति। तत् चिन्तनं तेषां भगवत्पादानां हृदये उदेतु। एतत् कृते भवन्तः उपायं चिन्तयन्तु, तदा छत्तीसगढ़े तु भविष्यति। आम् आम् आम्। अधुना छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य अध्यक्षाः सन्ति श्री नवीन शर्म महाभागाः, आचार्याः, वैयाकरणाः। ध्वनिः आयाति। तान् प्रार्थ्यन्ते इदानीं ते अत्र आमुखपटलेऽस्मिन् आगत्य समेषाम् अतिथीनां धन्यवाद ज्ञापनं व्याहरन्तु इति। आचार्याः अध्यक्षवर्याः श्री नवीन शर्म महाभागाः। ध्वनि न आयाति आचार्य, आवाज नहीं आ रही। जी आवाज नहीं आ रही है। नवीन की आवाज नहीं आ रही है। संस्कृतज्ञ लोग कथा कहें और संस्कृत के लिए कथा कहें, संस्कृत के संरक्षण के लिए कहें, तो देश हमारा अपने आप प्राचीन भारत हो जाए, जैसे हमारे नवीन। आवाज नहीं आ रही भाई, आवाज नहीं आ रही है आचार्य जी आपकी। ध्वनि न श्रूयते। ध्वनि न श्रूयते। जी अनम्यूट करिए, अभी आपका म्यूट है अभी, उसको अनम्यूट करिए। नहीं आ रही है। आप वहां पे ज्वाइन डायल का एक लेफ्ट में होगा, वहां पे आप क्लिक करिए। मान्य तकनीकी समस्या बाधते इदानीम् एतदर्थं ते इदानीं आचार्याः इदानीं रूपेन्द्र तिवारी महाभागाः श्रूयन्ते। आम् तर्हि प्रार्थ्यन्ते महोदयम् अत्र समेषाम् आगतानाम् अतिथीनां श्रोत्रीणां विदुषां विदुषीणां च एकतन्त्रेण आहोस्वित् यथेच्छं तत्र धन्यवाद ज्ञापनं व्याहरन्तु इति। धन्यवादाः मित्रमणयः मनीष शर्म महाभागाः। इदानीं अस्माकं 15 दिवसात्मक संस्कृत महोत्सवे समुपस्थिताः
ये विद्वांसः सन्ति ते वदामि। सर्वप्रथमम् अस्माकं कुलपति महाभागाः आदरणीयाः चक्रवाल महाभागाः, तदनन्तरं ये अनुपस्थिताः सन्ति अस्माकम् अध्यक्ष महाभागाः, तदनन्तरं राजन्ते अस्माकं मातरः विशिष्टातिथि पदं ये याः राजन्ते प्रोफेसर दीक्षित पुष्पा महाभागाः, तदनन्तरम् अस्माकं धर्म संस्कृति प्रचारकाः ये सन्ति पंडित द्वारिका नाथ झा महोदयाः, तदनन्तरं धर्मेंद्र कुमार पाठक महाभागाः राजन्ते। एतेषां सर्वेषाम् अहं धन्यवादान् व्याहरामि। भवन्तः अस्यां सभायाम् आमुखपटल माध्यमेन समुपस्थिताः, एतादृशी एव भवन्तः सर्वेषां कृपा अत्र भवेत् इति अहं वयं सर्वे इच्छामः। अतः पुनः सर्वेषां अहं वारं वारं धन्यवादं व्याहरामि। धन्यवादाः। धन्यवादाः कृतवद्भ्यः आचार्येभ्यः धन्यवादाः अस्माभिः अत्र समुपस्थाप्यन्ते। धन्यवादाः तिवारी महाभागाः। अधुना समाप्तिकालः आगतः इति, तर्हि 15 दिवसात्मक संस्कृत महोत्सवस्य आरम्भः जातः। स्वः प्रतियोगिता, परस्वः व्याकरण विषयस्य व्याख्यानम्, एतदनन्तरं प्रतियोगिता पुनः व्याख्यानम्, एतावदेव एवमेव तत्र क्रमेण तत्र व्याख्यानं कार्यक्रमाश्च तत्र भविष्यन्ति। एतदर्थं सर्वैः अत्र प्रतिदिनं 4 वादने आगन्तव्यं। स्वः 4 वादने प्रतियोगिता भविता, एतदर्थं प्रतियोगितां दर्शनाय श्रवणाय च आगन्तव्यमिति। अथ च परस्वः व्याकरण विदुषां प्रमोद शर्मणाम् आचार्याणां JNU तः ते वक्ष्यन्ति व्याख्यानं व्याकरण विषये, तर्हि तदपि श्रोतव्यमिति। तर्हि अद्य आरम्भः जातः। एतावदेव 22 दिनाङ्कं यावत् तत्र अस्माकं संस्कृत महोत्सवः प्रचल्यमानाः भविष्यन्ति इति। एतदर्थं प्रार्थये भवन्तः सर्वे आगत्य अत्र सानन्देन शृण्वन्तु। संस्कृत महोत्सवस्य आनन्दं च आत्मानुभवं च कारयन्तु, कुर्वन्तु च। अधुना शान्ति पाठाय संस्कृत शिक्षा सेवा संस्थानस्य वरिष्ठ सदस्याः सन्ति, आचार्य मोहन पाठकाः श्रूयन्ते। ते अत्र आमुखपटले आगत्य शान्ति पाठेन अत्र अस्याः संगोष्ठ्याः समापनं प्रति यास्यन्ति इति मन्ये। पाठकाचार्याः शान्ति पाठेन समुपस्थाप्य। हरिः ओम द्यौः शान्तिरन्तरिक्षगं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः, सर्वगं शान्तिः शान्तिरेव शान्तिः, सामा शान्तिरेधि। ओम शान्तिः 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 सुशान्तिर्भवतु। सर्वे जनान् नमो नमः। सर्वेभ्यो नमस्काराः। वयं स्वः मिलिष्यामः तत्र प्रतियोगितायाम्। एवमेव अस्माकं संस्कृत महोत्सवाः 22 दिनाङ्कं यावत् प्रचलिष्यन्ति। सर्वेभ्यः धन्यवादाः, नमस्काराश्च। नमस्कार।